निर्मिताङ्गः शुभ्रैरभ्रैरभ्रैरुपरिचितैरुत्तमीयूषवर्णैः आनन्दीन पुण्याधरिणन्दनसङ्गपाणिर्मुकुन्दः भूपादव्यसनाभिवितरन्वसन्दसूर्यौजनेरुषे नावादाचिरोजोर्मुखविदागनो यस्तवाग्लेयमब्धे अन्तस्तं यस्य विश्वं सुरनरकगो मुनिगन्धर्वदैत्यै चेत्रं ब्रह्मते तं त्रिपुरवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिरुद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं वीरकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानां आदिभूताय भूकृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशक्तचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुलेक्षणं सहारवक्षसलशोभितोस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याममयकाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीमद्विष्णुं विष्णुस्वयंकारो भूतभव्यभवद्प्रभुः भूतकृद्भूतभुद्भावो भूतात्मा भूतभावना विश्वं विष्णुर्वषट्कारो भूतभव्यभवद्प्रभुः भूतकृद्भूतभुद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः नारसिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुभूतानिरव्ययः सम्भवो भावनो भर्ता प्रभो प्रभुरीश्वरः स्वयं भूषम्भुरादित्य पुष्कराक्षोभः अग्राव्यशाश्वतकृष्णो लोहिताश्चादर्शनः प्रभुरतिरुद्धामा पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी मेधावी विक्रमक्रमः अनुत्तमो द्वादशज्ञात्मवान् सुरेशस्कर्णं शर्म विश्वरेखा प्रजाभवः महत्संवत्सरो कर्मांशान्तिः रुद्रो बहुशिरा बभ्रो विश्वयोनिः सुशिष्टवः अमृता शाश्वतस्थानो वरारो महातपः सर्वगा सर्वविद्वानो विश्वक्षेमो जनार्दनः वेदो वेदाध्यक्षो धर्माध्यक्षः सुधातनः चतुरात्मा चतुर्व्यूहा चतुर्दंशा चतुर्भुजः राजेश्वरोऽयनभोक्ता सहिष्णुर्जगदान्वितः अनघोविजयोपेता विश्वयोनिर्मनवसुः उपेन्द्रो वामनः प्रांशु अमोघस्तुतियोजितः अतीन्द्रसत्यः सर्गो दुतात्मा नियमो यमः वैद्यो वैद्यो सदा योगी वीरवामाधवो गुरुः अजिप्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्ति महाजुटिः अनिर्देशो श्रीमान् अभेयात्मा महाजगद्गुरुः महेश्वासो महीवर्ता श्रीनिवासः सतान्नति अनुरुद्धसुरानन्दो गोविन्दो गोविदापतिः हरिचिद्गमनोहंसा सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभः प्रजापतिः अमृत्य सर्वजुष्सिंहा सङ्घातादिमास्तिरः अजो दुर्मोक्षणस्यास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो दामा सत्यः सत्यपराक्रमः निमिषो निमिषस्तद्वि वाचस्पतिर्गणावलिः अग्रणीन्द्रामणि श्रीमान्यायो मेघासमीनः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रः आवन्तनो दुर्गामा सम्पूर्णः सर्ववन्दनः आसंवत्तको भग्ने अभियोगणीकरः सुप्रसादा प्रसन्नात्मा विश्वविश्वमुखुः सर्वत्र सप्तसहस्रादो नारायणोदरः असंख्येयो प्रमेयात्मा विशिष्टासिद्धपुत्रिये सिद्धार्थ सिद्धसङ्कल्प सिद्धिदानः उषाहि वृषभो विष्णु वृषकल्पा वृषोदरः वर्धनो वर्धमानश्च विविधसुरादरः सुविजोधुत्तरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपो शिबिविष्टप्रसादनः ओजस्येतो दुर्जराकरः रुद्रस्पष्टान्तरो मन्त्रचण्डं स्वभावचलन्ति
अमृतांशोद्भवोपानुशेषः औषधं दशसेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नरः कामः कामकृत्तान्त कामप्रभु युगादियुगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजनललित विष्णो विशिष्टविशेषाधिकण्ठीनौषधः क्रोधः क्रोधपुत्रः विश्वबाहुर्महीधरः प्राणदो वासवानिधः अपानिधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवानः वासुदेवो बृहद्वानो आदिदेवः बृहत्तरः अशोकस्तारणसार सोरस्तोर्यलेखनः अनुकूलसखावर्णः पद्मे पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भशरीरवृत् महार्षीर्बुद्धात्मा महाशोगडध्वजः अतुलस्तरभो भीमा समयज्ञो अविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवासमिदञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवानविनाशनः उद्भवत्वो मनोरेव श्रीगर्भपरमेश्वरः कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो योस्तान संस्थानस्थानदो गृहः परदे परमस्कर्ता पुरुषपुरुषसुवेक्षणः रामो विरामो विरजो मार्गो लेयो लयो लयः वीरशक्तिमतं श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठं पुरुष प्राणार्पणमृदुः हिरण्यगर्भो जगृद्धो व्याप्तो वायुरलोक्षणः ऋतुसुदर्शनकाल परमेश्वरिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तारणु प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधनः अनिर्विण्णसवितो भूधर्मयुगो महामहः नक्षत्रले विनक्षत्रे क्षमं श्याम समीयनः यज्ञो महेन्द्रस्य कससन्तं सदाङ्गले सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदा सुमुदा सूक्ष्मा सुकोटा सुरनुरोध मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनाशय सोव्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्से रत्नगर्भोदनेश्वरः धर्मकुद्धर्मे तदक्षरमक्षरम् अविज्ञाता सहस्राब्दुर्विधाता कृतलक्षणः कविस्थिनेमि संसंस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवबुद्धुः उत्तरो गोपतिर्गोप्त ज्ञानगम्य पुरातनः शरीरभूतमृगोत्र कपिलो भूरिदक्षिणः सोमभौमुतमः पुरिजित्पुरुषोत्तमः विनयोजेस्य सक्षसन्द्रो दासा दासा तथापतिः जीवो विनयदासाक्षी मुकुन्दो मितविक्रमः अम्बो निधिरसिक्तात्मा महोदरिशयोनकः अजो महानस्वाभाव्योदिता मित्रसमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः श्रीमदस्य जक्षो महाशृङ्गकृतान्तकृत् महाबलाहो गोविन्द सुखेन करकाङ्गदी योग्यो गम्भीरो गगनो गुप्तचक्रधराधरः वेदास्वाम्यो जगन्कृष्णो धरसङ्कर्षणो करुणो वारुणो भगवान् भगवानन्दे वनमाली हलायकः आदित्यो ज्योतिरादित्य सहिष्णुर्दशरथतमः सुधन्वा कण्ठपर्तु गाढो दरुणप्रदः दिव्यसिद्धरघुर्वादो वाचस्पतिरयोनिजः दिशामासामलसामा निर्वाणं पेशजं विशकु सन्न्यासकृष्णमाशान्तो निष्ठा शान्तिपरायणः सुवाङ्गा शान्तिदर्पष्टा कुमुदा कोडेशयः गोहितो गोपनिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृष्णः श्रीवत्सवक्षा श्रीवास श्रीमती श्रीमताम्बरः श्रीधर श्रीधर श्रीनिवास श्रीनिवासः श्रीधर श्रीधर श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छ स्वर्गसदानन्दो नन्दिर्ज्योतिगणेश्वरः वीरात्मा विधेयात्मा संकीर्तिः संशयः उदीर्णः सर्वतश्चक्षो रवीशस्य स्मृतस्थिरः भूषयो भूषणो भूते विशोकशोकनाशनः अचिष्मानच्युतः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरजा प्रद्युम्नो विधिविक्रमः कालनेमिः वीर सौर्यशोर्यनेश्वरः त्रिलोकात्मा
हरिः कामदेव कामपाल कामी कातकृता नमः हरिदेश पौरिष्णो वीरो नन्दो धनञ्जय ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्तनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महोरगः महाक्रतुर्महायज्ञ महायज्ञो महाहविः सव्यस्तोत्रं सुचिस्तोत्राणाप्रियः पूर्णापूरयिता पुण्य पुण्यलीलिरनामयः मनोजवते सकरो वसुरेता वसुप्रदः वसुदेव सर्वासुदेवः दर्पः दर्परो दुग्धो दुग्धरोधापराजितः विश्वमूर्ति महामूर्ति दीक्षमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एको नैकस्तवः किं जगत्परमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाकरी वीरभाविष्मशून्यो वृतासीन जलश्चरः अमानिमानसो मान्यो लोकस्वामी तिलोककृत सुमेधा मेधो धन्य सत्यमेधाधराधरः तेजो विशो दुर्धरः सर्वशस्त्रभृताम्बरः नग्रहो निग्रहो वेदो नैकशङ्को गदाधरः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भावा चतुर्वेदविदेववान् समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गा सुबन्धु तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाम सुलोचनः अर्को वादसहस्रङ्गे जयन्त सर्वविद्यैः सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महारथो महाकर्तो महाभूतो महानिधिः कुमुदा कुन्दर कुन्द पर्जन्य पावनो नलः अमृतांशो सर्वज्ञा सर्वतोमुखः सुलभा सुता सिद्ध चतुर्देशकृतापना जग्रोधोदुमरो चतुर्प्राणुरामरिसूदरः सहस्रास्ति सप्तजिह्वा सप्तैष सप्तवाहनः अमूर्तिरर्घोषिज्यो भयपुष्पयनाशनः अणुर्भक्तशूलो गुणर्निगमः अधृतः सप्तसहस्रावंशो वत्सवर्धनः भारवृद्धरितो योगी योगी सर्वकामदः आश्रमश्रमणक्षामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजिता सर्वसवो नियन्ता देहो यमः सत्त्ववान् शास्त्रिकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियारोध प्रियवर्धनः विहायते ज्योति सुरज्योतिसमुद्विभुः कविर्विलोचन सूर्य कविता रविलोचनः अनंतो बुधभुर्भोक्ता समितो नैकलोकः अनिर्विण्य सहामहि रोगाधिष्ठानवद्भुतः सना सना सानः कपिलव्ययः स्वस्तिदा स्वस्ति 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 दर्शनः आरोग्यं कुण्डली चक्रे विद्यभूषितः षड्वादिका सप्तमः सिद्धिरष्टपरीकरः अपुरोरपेशरो दक्षो दक्षिणकठिनावरः विश्वत्तमो वेदवय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः भुजो दुष्स्वप्ननाशनः वीरहारक्षणसंतो जीवनपयोस्थितः अनन्तरूपो नन्तशीर्षमुनिर्भयापः चतुरश्रोगवीरात्मा विदिशो व्याधिशो दिशः अनादिभूतो लक्ष्मी ध्रुवीरो जननो जन्मादिभीमो भीमपराक्रमः आधारणीयोदाता पुष्पाद प्रजाजः ऊर्ध्वदात पदाचार प्राण प्रणवपणः प्रमाणं प्राणनिलय प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरादिकः ऊर्ध्ववासवत्संसार सविता प्रपितामहः यज्ञो यज्ञपते यज्ञ यज्ञानो यज्ञवाहनः यज्ञकृत्यज्ञकृत्यज्ञे यज्ञभुक्यज्ञसाधनः यज्ञातकुर्यज्ञतुल्यमन्नालये आत्मयोनि स्वयं जातो वैखानः सामुदायः देवकीनन्दनस्वत्यातिथीपापनाथनः शैखमुन्नन्दकी चक्रे सार्धदन्वागदाधरः तडागपाणिरक्षोभ्य सर्वप्रवीणायतः शैखमुन्नन्दकी चक्रे सार्धदन्वागदाधरः तडागपाणिरक्षोभ्य सर्वप्रवीणायतः श्री सर्वप्रवीणाय ओम नमः परमाले गति शांति शक्ति चक्री जननकरी श्रीमान नारायण विष्णु वासुदेव विष्णु परमाले गति शांति शक्ति चक्री
चक्रीचनन्तकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गरीशाद्रि शङ्की चक्रीचनन्तकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु नमः इति तन्त्रीकनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं श्रेष्ठं तुल्यादित्यं यस्यापि परिकीर्तयेत् नासुखं प्राप्यादित्यसोमुद्यजमानः वेदान्तको ब्राह्मणस्याक्षत्रियोगिनी भवेत् वैश्वोदरसमुद्रसारसुन्दरमवाप्यात् धर्मार्थी प्राप्यात् धर्मार्थार्थी चाप्यापयात् कामानवाप्यात् कामी प्रयाति चाप्यापयात् भक्तिमानससोदाय सुखिसद्गतमानः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यस्य प्राप्नोति विप्राज्यादिप्राधान्यमेव अजरां श्रीमाप्नोति श्रेयं प्राप्नोत्तमम् न भयं प्राप्नोति वीर्यं तेजस्य विन्दति भवत्यलोको युतिमान् नररूपगुणान्वितः रोगात् मुच्यते रोगात् बद्धो मुच्येत बन्धनात् नयात् मुच्येत वीरस्तु मुच्येतापन्नापरः दुर्गान्वितरत्यासु पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवास्य यो मध्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानाम् असुखं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते हेमस्तममदीयानां श्रद्धा भक्तिसमन्वितः ये आत्मा सुखशान्ति श्रीस्तुतिकीर्तिभिः न क्रोधो न